नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये भाजपा दलस्य विधानसभा नेतृत्वस्थाने चातन्नूर मण्डल विधानसभाङ्गः श्री बी गोपकुमार महोदयः चितः अस्ति। विधानसभायाम् आहत्य भाजपा दलस्य त्रीणि सामाजिकानि सन्ति। भाजपा दलस्य राज्य अध्यक्षः श्री राजीव चंद्रशेखर MLA एव अस्य नाम निर्देशितवान् अस्ति। अतीतदिने अधिवक्तृ निर्वाचने सः स्थानाशी आसीत् च। कांग्रेस दलमुपेक्ष्य भाजपा संघे प्रविष्टः श्री बी गोपकुमार भाजपा दलस्य मेखलाध्यक्षः SNDP चातन्नूर अध्यक्षश्च भवति। अध्यापकवृत्तेः विरतः सः ऊर्ज्जस्वलः संघाटकश्च भवति। अभिनन्दनानि। आगोलसम्पन्नः तेषां विदेशनिक्षेपाणां सुरक्षितसङ्केतस्थानमिति ख्यातिः स्विट्जर्लैण्ड् राज्यम् अभिभाव्य हाङ्काङ्ग् राष्ट्रम् अलभत। प्रमुख आगोल परामर्शकार स्थापनस्य बोस्टन् परामर्शकार संघस्य नूतन पठने एषः सुप्रधानः निर्णयः आयाति। चैना राष्ट्रात् आगताः वर्धित विदेशनिक्षेपाः 25-द्विसहस्रतमवर्षस्य सुप्रधान IPO प्रकटनानि च ईदृशविजयपथम् आरोढुं हाङ्काङ्ग् राष्ट्रं पर्याप्तम् अभवत्। हाङ्काङ्ग् राष्ट्रवत् सिङ्गपूर् राष्ट्रमपि 30-द्विसहस्रतमवर्षं यावत् 9% वित्तवृद्धिं प्राप्नुयाताम् इति वित्तविदग्धाः अभिप्रयन्ति। धन्यवादः।